कुसुमदशन नामा सर्वगन्धर्वराजः शिशुशशधरमौलेर्देवदेवस्य दासः स खलु निजमहिम्नो भ्रष्ट एवास्य रोषात् स्तवनमिदमकार्षि दिव्यदिव्यं महिम्नः सुरवरमुनिपूज्यं स्वर्गमक्षैकहेतुं पठति यदि मनुष्य प्राञ्जलिर्नान्यचेतः व्रजति शिवसमीपं किन्नरैः स्तूयमानः स्तवनमिदममोघं पुष्पदन्तप्रणीतम् आसमप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम् अनुपम्यं मनोहारी शिवमीश्वरवर्णनम् श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल्बिषहरेण हरप्रियेण कण्ठस्थितेन पठितेन गृहस्थितेन सुप्रीणीत भवति भूतपतिर्महेशः। इत्थेषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेश प्रीयतां मे सदाशिवः। अर्पिता तेन देवेश प्रीयतां मे सदाशिवः। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय।